ज्ञश्च विधिज्ञश्च निर्णायकाः विनायकाः सुपुण्यं हिमाचलं भारते पंच नदस्ततो महान फागली महाविद्यालयो रम्यः तत्रापि खलव्यं सभा भवतां विदुषां तत्र विनोदाय च निम्नधीः प्रस्तोतुं कामये किञ्चित् धन्या वैदिक परंपरा धन्या वैदिक परंपरा अयमान्यः वैदिक परंपरां विषये किं वदामि यथा मृत्तिकां विना घटः तंतुं विना पटः चंद्रं विना यामिनी मेघं विना सौदामिनी रसं विना कविता न राजते तथे वैदिक परंपरां विना भारत देश न शोभते भारत देश न शोभते अयमान्यः अहमत्र रवः संपादयितुं नागतवान् अहम तु भवताम् अभिलषितस्य विषयस्य भवताम् मनसि हृदयश्च धन्या वैदिक परंपरायाः बीजम् आरोपयितुम् आगतवान् अयि मान्यः धन्यम् इदं वचनम् यत् धन्या एषा वैदिक परंपरा धन्या ते ऋषयः मुनयश्च ये अस्याः वैदिक परंपरायाः मूलम् आधारश्च आरोपितवन्तः मान्यः वैदिक परंपरायाः मूल आधारा तु वेदाः सन्ति यतोक्तं च वेदोऽखिलो धर्ममूलम् वेदोऽखिलो धर्ममूलम् मान्यः वयम् मध्य पश्यामः चेत् रोम मित्र युनान देशा स्वस्तित्वं नाशितवन्तः तस्य कारणम् एकमेव संस्कृतेः परम्परायाः च लोपः किञ्च अस्माकं परम्परा तु वैदिककालात् अद्य पर्यन्तं यथावदस्ति तस्य मूलकारणम् अस्माकं ज्ञान विज्ञान धर्माणाम् अधिष्ठातः वेदाः सन्ति मान्यः संपूर्ण वेदानां ध्येयम् एकेन सूत्रेण आचार्य स्वयं सुस्पष्टम् इष्ट प्राप्त्य अनिष्ट परिहार्योः अलौकिकम् उपायम् यो ग्रन्थो वेदयति स वेदः मान्यः एषा वैदिक परम्परा अस्ति विद्यते यत्र भारतीयानां सर्वस्वं निहितम् अस्ति किञ्च समयाधुना किञ्चित् परिवर्तितो अस्ति सर्वत्रापि अहं भावः लोभः ईर्ष्या भावेन लिप्तः जनाः दृश्यन्ते सर्वत्रापि पश्यामः यत् विद्यालये छात्राध्यापकं न द्रियन्ते गृहे पत्नी पतिं न द्रियन्ते पुत्र पिता न द्रियन्ते देशवासिनः देशं न द्रियन्ते सर्वत्रापि आतंकस्य वातावरणं दृश्यते उक्तं यथा अत्याचारः समायुक्तः कष्टदाता भयंकरः सर्वत्र प्रसृतः जाता आतंकः दुःखदायकः आतंकः दुःखदायकः मान्यः एवम् अस्माकं परम्परा कदापि न भविष्यति अस्माकं परम्परा तु सर्वहितकरी सुमार्गदर्शी भ्रातृव्यभावा एतादृशा अनेका विषया अस्माकं ग्रन्था उन्मुक्ततया निगदयन्ति मान्यः देशवासिना कृते अद्य किम् उपदिष्टि यथा एतत् देशा प्रसूतस्य सकाशात् अग्रजन्मनः त्वं त्वं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवः पृथिव्यां सर्वमानवः एवम् अस्ति अस्माकं वैदिक परम्परा पुत्रस्य कर्म नैष्ठत्वं कठोपनिष्टि उपदिष्टि यथा बहूनामेमि प्रथमो बहूनामेमि मध्यमा किं सुज्ञमस्य कर्तव्यं यन्मया अद्य करिष्यति यन्मया अद्य करिष्यति मान्यः एवम् अस्ति अस्माकं वैदिक परम्परा अस्माकं वैदिक परम्परायां तु मात्री देवो भव पित्री देवो भव आचार्य देवो भव अतिथि देवो भव एवम् अस्ति अस्माकं वैदिक परम्परा अत्र गौ केवलं पशुत्वं न भजते अपि तु मातृत्वं भजते अत्र नारी नारी नास्ति अपि तु देवी रूपत्वं भजते एवम् अस्ति अस्माकं वैदिक परम्परा यथा उक्तं च यत्र नार्यस्तु पूज्यन्ते रमन्ते तत्र देवताः एवम् अस्ति अस्माकं वैदिक परम्परा किञ्च अधुना केचन जनाः प्रातः उत्थाय किं कुर्वन्ति यथा वाट्साप्य नमः फेसबुकाय नमः इन्स्टाग्रामाय नमः इत्यादिभिः क्रियाभिः तेषां जागरणं भवति किञ्च अस्माकं परम्परा तु कराग्रे वस्ते लक्ष्मी कर मध्ये तु सरस्वती कर मूले तु गोविन्दः प्रभाते कर दर्शनम् एवम् अस्ति अस्माकं वैदिक परम्परा कर्तव्या कर्तव्यतानां सुगमः पाठ अत्र उपदिष्टि यथा दृष्टिपूतं निषेधपादं वस्त्रपूतं जलं पिबेत् सत्यपूतं वेदवाणी मनःपूतं समाचरेत् मान्यः वयम् एकस्य कुटुम्बस्य विषये न वदामः एकस्य देशस्य विषये न वदामः वयं तु सम्पूर्णां धरां स्वकुटुम्बं स्वीकुर्मः
यथोक्तम च अयम् निजः परो वेति गणना लघु चेतसाम् उदार चरिता नाम तु वसुधैव कुटुम्बकम् वसुधैव कुटुम्बकम् एवम् अस्ति अस्माकं वैदिक परम्परा मान्यः अस्माकं वैदिक परम्परा कदापि न कथयति यत् अहम् सुखी भवामि अहम् निरामय भवामि अहम् भद्राणि पश्यामि अपि तु अस्माकं वैदिक परम्परा तु सर्वेषां हितानां कल्याणं कामनां कुर्वन्ति यथोक्तम् च सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् मा कश्चित् दुःखभाग् भवेत् अतः वक्तुं शक्नुमः अस्माकं वैदिक परम्परा धन्यत्वं भजति धन्यत्वं भजति अतः धन्या एषा वैदिक परम्परा इत्युक्त्वा विरमामि धन्यवादः जयतु संस्कृतं जयतु धन्या वैदिक परम्परा धन्यवादः।